अभिवादये अहमस्मि गवीषद् द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। हरियाणा जम्मू कश्मीर राज्ययोः विधानसभा निर्वाचनपरा मतगणना अद्य प्रातः 8:00 भवेत्। मतानां गणना अपराह्नं यावत् परिणामाः समक्षम् आगच्छेयुः। मालदीव देशस्य राष्ट्रपतिः मोहम्मद मुइज़्ज़ू इत्येषः स्वपत्न्या सह अवलोकयेत् ताजमहल इत्येतत्। आगरा नगरस्य अनन्तरं मुम्बईनगरं गच्छेत् मुइज़्ज़ूः। स्वीय प्रतिनिधिमण्डलेन सह व्यापारि सम्मेलने भवेत् सम्मिलितः। भारतीय वायुसेना अद्य आचरति स्वीयं 92तमं स्थापनादिवसम्। चेन्नईनगरे भवेत् मुख्यायोजनम्। विभिन्न श्रेणीषु 64 एयरक्राफ्ट्स इत्येतेषां भवेत् प्रदर्शनम्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य 70तमवर्षीयान् राष्ट्रियचलच्चित्रपुरस्कारान् प्रदद्यात्। अभिनेता मिथुन चक्रवर्ती चलच्चित्रजगतः सर्वोच्चसम्माननं दादा साहब फाल्के इति पुरस्कारेण भवेत् सभाजितः। भारतीयेन कनिष्ठवर्गीयेन लक्ष्यवेधकदलेन लीमानगरे अन्तिमदिने स्वर्णपदकेन एकेन सहितं 5 पदकानि विजितानि। आहत्य 24 पदकानि विजित्य पदकतालिकायां शीर्षत्वम् अभजत भारतम्। हरियाणा जम्मू कश्मीर इति प्रदेशद्वये कः प्रशासनं रचयिष्यति इति निर्णयः अद्य मध्याह्नं यावत् स्पष्टं भवेत्। जम्मू कश्मीरे हरियाणा राज्ये च संजातं विधानसभा निर्वाचनानन्तरं मतगणना अद्य प्रातः 8:00 समारभेत। अत्रान्तरे प्रथमं तावत् प्रैषमतपत्राणां गणना भवेत्। तावत् निर्वाचनायोगेन सुचारुतया मतगणनार्थं राज्ये व्यापकाः प्रबन्धाः प्रकल्पिताः सन्ति। सममेव आयोगेन वेबफलके www.eci.gov.in इत्यत्र मतगणना सम्बद्धं परिणामं द्रष्टुमपि व्यवस्था कृता अस्ति। मतगणना केन्द्रेषु त्रिस्तरीया सुरक्षा व्यवस्था अस्ति। तावत् जम्मूकश्मीरे 73,800 प्रत्याशिनां राजनीतिकः भाग्यनिर्णयः भविष्यति। अवधेयं यत् जम्मूकश्मीरस्य 90 विधानसभासनेभ्यः 3 चरणेषु मतदानं समायोजितमासीत्। तत्रैव हरियाणाराज्ये मतगणनार्थं 22 जनपदेषु 90 मतगणनाकेन्द्राणि स्थापितानि सन्ति। द्वयोः विधानसभा निर्वाचनयोः परिणामेषु समेषां दृष्टिः भवेत्। मालदीव देशस्य राष्ट्रपतिः मोहम्मद मुइज़्ज़ू अथ तदीया पत्नी साजिदा मोहम्मद इत्येषा अद्य ताजमहल इति स्मारकं द्रष्टुं गच्छेताम्। अधिकारिभिः सूचितं यत् आगरा विमानपत्तनस्थले सम्प्राप्ते सति मुइज़्ज़ू इत्येतस्य अथ तदीयपत्न्याः स्वागतं मुख्यमन्त्री योगी आदित्यनाथः, राज्यमन्त्री योगेन्द्रोपाध्यायः च कुर्याताम्। ध्येयं यत् 4 दिनात्मिकीं यात्रामुद्दिश्य भारतं समागतः मालदीव देशस्य राष्ट्रपतिः आगरा स्मारकम् अवलोकनानन्तरं मुम्बईनगरं गच्छेत्। तत्र सः निजप्रतिनिधिमण्डलेन समं व्यापारसम्मेलने सहभागितां समाचरेत्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य नवदिल्लीस्थिते विज्ञानभवने आयोज्यमाने 70तमे राष्ट्रियचलच्चित्रपुरस्कारसमारोहे पुरस्कारान् प्रदद्यात्। अत्रावसरे सूचनाप्रसारणमन्त्री अश्विनी वैष्णवः अथ अन्ये वरिष्ठाः गणमान्याः अपि उपस्थिताः भवेयुः। अत्रान्तरे अभिनेता मिथुन चक्रवर्ती इत्येषः भारतीयचलच्चित्रजगतः सर्वोच्चसम्माननेन दादा साहेब फाल्के इति पुरस्कारेण सम्मानितः भवेत्। तावत् ऋषभशेट्टिः चलच्चित्राय कान्तारा इत्येतस्मै श्रेष्ठाभिनेतुः पुरस्कारं प्राप्नुयात्। नित्या मेनन इत्येषा तमिलचलच्चित्राय थिरुचित्रम्बलम् इत्येतस्मै अथ मानसी पारेख इत्येषा गुजराती चलच्चित्राय कच्छ एक्सप्रेस इत्येतस्मै श्रेष्ठाभिनेतृत्वेन पुरस्कारं प्राप्नुयाताम्। अत्रान्तरे विविधविधाभ्यः चितानि चलच्चित्राणि अपि पुरस्कृतानि भवेयुः।
अद्य भारतीयवायुसेनायाः 92तमः स्थापनादिवसः अस्ति। ऐषमः वायुसेनायाः मुख्यसमारोहः चेन्नैनगरे आचर्यते। एतस्मिन् अवसरे विभिन्नश्रेणीषु 64 एयरक्राफ्ट्स् इति व्योमयानानि प्रदर्शितानि भवेयुः। समारोहे एतस्मिन् एयर चीफ मार्शल पदासीनः अमरप्रीत सिंहः अथ चीफ ऑफ डिफेंस स्टाफ पदासीनः जनरल अनिल चौहान इत्यसौ अपि उपस्थितः भवेत्। कार्यक्रमे एयर चीफ मार्शल अर्थात वायुसेनाध्यक्षः अमरप्रीत सिंहः वायुसेनायाः अधिकारिणः संबोधयेत्। केंद्रीय गृहमंत्री अमित शाह सोमवासरे नवदिल्ल्यां वामपंथोग्रवाद प्रभावित राज्यानां मुख्यमंत्रिभिः सह समीक्षोपवेशनस्य अध्यक्षतां कृतवान्। उपवेशने आंध्रप्रदेश, बिहार, छत्तीसगढ़, झारखंड, तेलंगाना, ओडिशा, महाराष्ट्र, मध्यप्रदेश इत्येतेषां राज्यानां मुख्यमंत्रिणः सम्मिलिताः अभवन्। तत्र संबोधनक्रमे अमित शाहः प्रधानमन्त्रिणः मोदिनः 47-अधिक-2000 वर्षं यावत् विकसित भारतपरं संकल्पं स्मृतवान्। अमित शाहः तत्र उक्तवान् यत् अन्तिमां व्यक्तिं यावत् विकासः प्रापणीयः अस्ति, अथ नक्सल प्रभावः सर्वथा समापनीयः भवेत्। हमारे देश के प्रधानमंत्री जी ने हमारे देश की जनता के सामने 2047 तक विकसित भारत का उद्देश्य रखा है। अगर ट्राइबल क्षेत्र में दूर दराज के गांवों तक, दूर दराज की व्यक्तियों तक सभी मायनों में विकास को पहुंचाना है, तो उसके खिलाफ सबसे बड़ा हर्डल कोई है तो ये नक्सलवाद है। अंतिम व्यक्ति तक अगर विकास पहुंचाना है तो हमें नक्सलवाद को पूर्णतः निर्मूल करना पड़ेगा। गृहमंत्री तत्र एतदपि उक्तवान् यत् वामपन्थोग्रवादं विरुध्य प्रवर्तमानं युद्धम् अन्तिमे चरणे अस्ति। 26-अधिक-2000 मार्च मासं यावत् देशः अनया समस्यया मुक्तः स्यात् इति। वामपंथी उग्रवाद की लड़ाई अब अपने अंतिम चरण में है, ऐसा हम कह सकते हैं। और मैं विश्वास के साथ आप सभी को बताना चाहता हूं कि 2026 मार्च तक आप सभी के सहयोग से ये देश दशकों पुरानी समस्या से मुक्ति पा लेगा। अब हमें एक अंतिम प्रहार करने की जरूरत है, फाइनल पुश की जरूरत है। योगी प्रशासनं वाराणस्याम् अनेकानि विकासकार्याणि कारयति। एतन्निमित्तमेव मुख्यमंत्री योगी आदित्यनाथः सोमवासरे विकासकार्याणि निरीक्ष्य आवश्यकनिर्देशान् तत्र प्रदत्तवान्। मुख्यमंत्री योगी आदित्यनाथः सिगरा स्थिते डॉक्टर संपूर्णानंद स्पोर्ट्स स्टेडियम इत्येतस्य क्रीडा प्रांगणस्य नवीकरणकार्यम् अपि निरीक्षितवान्। सहैव मैदागिन् इत्यत्र स्थिते टाउन हॉल प्रांगणे निर्माणाधीनस्य भव्यापणकेन्द्रस्य विकासपरियोजनाः अपि निरीक्षितवान्। मुख्यमंत्री योगी आदित्यनाथः स्वीये संबोधनक्रमे तत्र स्पष्टं कृतवान् यत् दुर्जनशक्तिः सावधाना भवेत्। ये खलु असामाजिकं कार्याचरणं कुर्युः ते अवश्यं कठोरदण्डं प्राप्नुयुः इति। भाजपा इत्येतस्य दलस्य राष्ट्रीय प्रवक्ता शाहजाद पूनावाला इत्यसौ कांग्रेस इत्येतस्य दलस्य नेतारं नासिर हुसैन इत्येतमालक्ष्य आक्षेपं कृतवान्। असौ उक्तवान् यत् कांग्रेस इत्येतत् हि दलम् इच्छति यत् वक्फ बोर्ड इत्यस्य पार्श्वे सम्पत्तीनाम् असीमिताः अधिकाराः भवेयुः, अथ सम्पत्तिसम्बद्धानि प्रकरणानि प्राधिकरणेषु विवादाधीनानि एव तिष्ठेयुः। पश्चिम बंगाल राज्यस्य आर्जीकर दुष्कर्म हत्या प्रकरणस्य मासद्वयं व्यतीतं, पुनरपि परं पीडिता न्यायं नैव प्राप्तवती। प्रदर्शनकारिणः चिकित्सकाः निरन्तरं न्यायं निवेदयन्ति। एतस्मिन् प्रकरणे भारतीयचिकित्सासङ्घेन सोमवासरे राष्ट्रव्यापिनी मन्त्रणा समाचरिता। अत्रान्तरे भारतीयचिकित्सासङ्घस्य अध्यक्षः डॉक्टर सुवरङ्कर दत्ता इत्येषः विरोधप्रदर्शनं कुर्वतां पश्चिम बंगाल राज्यस्य चिकित्सकानां समर्थने अक्टोबर मासस्य 9 दिनाङ्के राष्ट्रव्यापी विरोधप्रदर्शनार्थम् आहूतवान् अस्ति।
लेबनान देशस्य तटवर्ती नगरे टायर इत्यत्र रात्रौ विस्फोटः सञ्जातः। इस्राएल देशस्य सेनायाः अरबीति प्रवक्ता जनान् सञ्चेतितवान् यत् ते आगामि सूचनां यावत् नदीतः दक्षिणं प्रति लेबनान देशस्य समुद्रतटेषु नैव गच्छन्तु इति। इस्राएल देशस्य सेना एतदपि उक्तवती यत् वायुसेना दक्षिणवर्ति लेबनान देशे हिजबुल्लाह सम्बद्धेषु शरणस्थलेषु व्यापकं विस्फोटं करोति स्म, यत्र इस्राएल देशस्य सैनिकद्वयं मृत्युम् उपगतम्। पेरू देशस्य राजधान्यां लीमा नगरे आयोजितायां कनिष्ठवर्गीयायां लक्ष्यवेध विश्व चैम्पियनशिप इत्येतस्यां प्रतियोगितायां भारतीयेन दलेन स्वीयं भद्रं प्रदर्शनं कृतम्। कनिष्ठवर्गीयायां लक्ष्यवेध विश्व चैम्पियनशिप इत्येतस्यां प्रतियोगितायां भारतदलेन आहत्य 24 पदकानि विजितानि, येषु 13 स्वर्णपदकानि अन्वितानि सन्ति। प्रतियोगितायां तावत् 24 पदकानि विजित्य भारतं शीर्षस्थाने अवर्तत। प्रतियोगितायाः अन्तिमे दिने भारतदलेन एकं स्वर्णपदकं समेत्य 5 पदकानि विजितानि सन्ति। शारदीय नवरात्रस्य अद्य 6ठं दिनमस्ति। अधिदेशं शारदीय नवरात्रस्य सोत्साहं समाचर्यमाणमस्ति। अत्रान्तरे मातुः विभिन्नस्वरूपाणां पूजा विधीयमाना अस्ति। अत्र क्रमे दिल्लीस्थिते झण्डेवाला देवी मन्दिरे आरती अनुष्ठितं गता। नवरात्रस्य 6ठे दिने मातुः कात्यायनी इत्येतस्याः पूजा विधीयते। मान्यतानुसारं मातुः कात्यायन्याः पूजनेन सकलपापनाशनं भवति। तत्रैव अयोध्यानगरस्थिते मन्दिरे अपि मातुः आराधनार्थं भक्ताः तत्र प्राप्नुवन्तः सन्ति। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।